अन्धककृत श्री शिवस्तुति। नमोऽस्तु ते भैरव भीममूर्ते त्रैलोक्यगोप्त्रेषितशूलपाणे कपालपाने भुजगेशहार त्रिनेत्र मां पाहि विपन्नबुद्धिम्। जयस्व सर्वेश्वर विश्वमूर्ते सुरासुरैर्वन्दितपादपीठ त्रैलोक्यमातर्गुरवे वृषाङ्क भीतः शरण्यं शरणागतोऽस्मि। त्वं नाथ देवः शिवमीरयन्ति सिद्धाहरं स्थानुमहर्षिताश्च भीमं च यक्षामनुजा महेश्वरं भूतानि भूताधिपमुच्चरन्ति निशाचरास्तूग्रमुपाचरन्ति भवेति पुण्या पितरो नमस्ते। दासोऽस्मि तुभ्यं हर पाहि मह्यं पापक्षयं मे कुरु लोकनाथ। भवांस्त्रिदेवास्त्रियुगस्त्रिधर्म त्रिपुष्कराश्चासि विभो त्रिनेत्र त्रयारुणिस्त्वं श्रुतिरव्ययत्मा पुनीहि मां त्वां शरणं गतोऽस्मि। त्रिनाचिकेतास्त्रिपदप्रतिष्ठा षडङ्गवित् स्त्रीविषयोष्वलुब्धः त्रैलोक्यनाथोऽसि पुनीहि शम्भो दासोऽस्मि भीतः शरणागतस्ते। कृतो महाशङ्कर ते पराधो मया महाभूतपते गिरीश। कामारिणार्निर्जितमानसेन प्रसादये त्वां शिरसा नतोऽस्मि। पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां देवदेवेश सर्वपापहरो भव। मम दैवापराधोऽस्ति त्वया वै तादृशोऽप्यहम् स्पृष्टः पापसमाचारो मां प्रसन्नो भवेश्वर। त्वं कर्ता चैव धाता च जयत्वं च महाजय। त्वं मङ्गल्यस्त्वमोङ्कारस्त्वमोङ्कारो व्ययो धृतः। त्वं ब्रह्मसृष्टिकृन्नाथस्त्वं विष्णुस्त्वं महेश्वरः। त्वमिन्द्रस्त्वं वषट्कारो धर्मस्त्वं तु हितोत्तमः। सूक्ष्मस्त्वं व्यक्तरूपस्त्वं त्वमव्यक्तश्च धीवरः। त्वया सर्वमिदं व्याप्तं जगत्स्थावरजङ्गमम्। त्वमादिरन्तो मध्यं च त्वमेव च सहस्रपात्। विजयस्त्वं सहस्राक्षो चित्तपाख्यो महाभुजः। अनन्तः सर्वगो व्यापी हंसः पुण्याधिकोच्युतः। गीर्वाणपतिरव्यग्रो रुद्रः पशुपतिः शिवः। त्रैविन्द्यस्त्वं जितक्रोधो जितरातिर्जितेन्द्रियः। जयश्च शूलपाणिस्त्वं पाहि मां शरणागतम्। इति श्रीवामनपुराणान्तर्गत अन्धककृत शिवस्तुतिः।